ओम नमः श्रीमत्परमहंसास्वादितचरणकमलचिन्मकरन्दाय भक्तजनमानश्रीवासाय श्रीरामचन्द्राय नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। सर्वेभ्यः सादरं नमस्काराः। सप्तदिवसीयायाः किरणावली ग्रन्थमाश्रित्य समायोजितायाः अस्याः कार्यशालायाः अस्मिन् सम्पूर्तिसत्रे मञ्चम् अलङ्कुर्वाणाः येषां गभीरम् उद्बोधनं सद्यः अस्माभिः श्रुतं देहली विश्वविद्यालयस्य प्राक्तनाचार्याः अथ च महर्षिवाल्मीकि संस्कृतविश्वविद्यालयस्य पूर्वकुलपतयः श्रद्धेयाः भरद्वाजमहाभागाः सम्प्रति नूतनतया कार्यभारं गृहीतवन्तः उत्तराखण्ड संस्कृत विश्वविद्यालयस्य कुलपतयः प्रोफेसर रमाकान्त पाण्डे महाभागाः अस्य कार्यक्रमस्य आध्यक्षं निर्वहन्तः देहली विश्वविद्यालयस्य अध्यक्षाः एवं मञ्चम् अलङ्कुर्वाणाः न्यायस्य महान्तः मनीषिणः अस्मत् मित्राणि प्रोफेसर महानंद झा महाभागाः अस्य महाविद्यालयस्य संस्कृत विभागस्य आचार्या प्रोफेसर अनीता राजपाल महाभागाः एवं अस्यां परिषदि विराजमानाः मम पुरतः अनेके न्यायस्य विद्वांसः यथा तावद् धिताल महाभागाः अथ च लक्ष्मी नेवपाने महाभागाः अन्ये अनेके आचार्याः बिम्ली महाभागाः अस्य महाविद्यालयस्य संस्कृत विभागस्य समेपि उत्साहवन्तः आचार्याः अथ च अस्यां कार्यशालायां भागं गृहीतवन्तः समेपि शोधार्थिनः जिज्ञासवः छात्राः। अत्यन्तं तावत् प्रमोदस्यायं प्रसङ्गः यद् अस्यां कार्यशालायां प्रायः भवन्तं सर्वं विलोक्य सहसा मम स्वकीयं छात्रजीवनं मम बुद्धौ आगतम्। अस्माकं वाराणस्यां काश्यां छात्रजीवने एवं भूताः कार्यशालाः बह्व्यः कार्यशालाः अभवन्। अनन्तरं यदा तावद् अध्यापनम् अहं गृहीतवान् अध्यापनकाले तावद् एवं भूतानां कार्यशालानां दर्शनं यदा कदा क्वचित् भवति। अत्र इमां सभां विलोक्य सहसा काश्याः स्मरणम् आगतं। यथा प्रतीयते काश्याः इयं सभा। भवन्तः वस्तुतः यदा इयं कार्यशाला सम्पूर्णानन्द संस्कृत विश्वविद्यालये भवति, लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये भवति, तदा सामान्यं किमपि महत् वैशिष्ट्यं नास्ति। परञ्च यदा इयं कार्यशाला किरणावली विषयम् अधिकृत्य हिन्दू महाविद्यालये भवति तदा एतस्य माहात्म्यं वर्धितं भवति, एतस्य अत्यन्तं महत्त्वं वर्धते। अत्र यत् पत्रम् अस्माभिः दृष्टं किरणावली विशेषतः किरणावलीम् आश्रित्य अत्र अनेके विषयाः चर्चिताः यथा पदार्थोद्देश्य प्रकरणं, साधर्म्य वैधर्म्य प्रकरणं, द्रव्यस्य प्रकरणम्, अथ च तमसः पदार्थत्व खण्डनं, शक्ति सादृश्यादीनां तावद् द्रव्यत्व खण्डनम् एवं सर्वम् एवम् अत्र अनेके विषयाः जलस्य वायोः तमसः बहुविधं विवेचनं जातं। तत्रैव निःश्रेयस् अपि एकः विषयः अत्र निर्धारितः अस्ति। वस्तुतः अस्माकं याः भारतीयाः विद्याः विशेषतः तावत् दर्शनानि विद्यन्ते तेषां परमं प्रयोजनं तावत् परम पुरुषार्थप्राप्तिः मोक्षः एव। सर्वेषु दर्शनग्रन्थेषु मोक्षविषयिणी भूयसी चर्चा प्राप्यते, यतः समेषां दर्शनानां परमं प्रयोजनं तदेव अस्ति। एवमेव तावत् न्यायविषयेपि न्यायविषयस्य यदा अवतारः जातः गौतमेन यदा प्रथमं सूत्रं विरचितं तदा लिखितं प्रमाणादीनां षोडशपदार्थानां तत्त्वज्ञानात् निःश्रेयसाधिगमः। निःश्रेयसमेव परमं प्रयोजनं, तदतिरिक्तम् अन्यत् किमपि न। तदतिरिक्तं यत् किमपि आयाति तद् यद् मुख्यलक्ष्यम् अस्ति तदन्तर्भूतम् अस्ति। परमप्रयोजनं तावत् मोक्षप्राप्तिरेव। स च मोक्षः कथं सिद्ध्यति, कथं तस्य सिद्धिः कर्तुं शक्यते, तदा उच्यते यद् दुःखजन्म प्रवृत्ति
मिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायाद् अपवर्गः तस्य लक्षणमपि विहितं तदत्यन्तविमोक्षोपवर्गः। तदत्यन्तविमोक्षोपवर्गः नाम दुःखात्यन्तविमोक्षः एव अपवर्गः। तस्य अपवर्गस्य सिद्धिः कथं? तदा उच्यते जन्म प्रवृत्ति दोष मिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायाद् अपवर्गः इति महान् तत्र कृतः अस्ति। किरणावली ग्रन्थे तावत् निःश्रेयसं पुनः दुःख निवृत्ति आत्यंतिकी इति तत्र पदं प्राप्यते। निःश्रेयसं किं तावत् दुःख निवृत्तिरात्यंतिकी, आत्यंतिकी दुःख निवृत्तिरेव निःश्रेयसम् इति किरणावल्यां लिखितं। तदग्रे लिख्यते अत्र वादिनाम् अविवादेव, अत्र विमतिः नास्ति, सर्वेपि अवगच्छन्ति यद् आत्यन्तिक दुःख निवृत्तिरेव मोक्षः। परञ्च अत्र महान् विचारः कृतः अस्ति, आत्यन्तिक दुःख निवृत्तिः कथं भविष्यति, आत्यन्तिकत्वं नाम किं तत्र चिन्तयन्ति। आत्यन्तिकत्वं नाम तत्र अत्यन्ताभावः, दुःखात्यन्ताभावः मुक्तिः। तदा कश्चन पृच्छति अत्यन्ताभावस्तावत् नित्यः, नित्यं नित्यः, तर्हि अत्यन्ताभावः नित्यः चेत् दुःखात्यन्ताभावः अपि नित्यः, दुःखस्य हानिरेव न भविष्यति, दुःखस्य नाशेव न भविष्यति, कथं तावत् मोक्षसिद्धिः इति तत्र विचारः तावद् विस्तरेण विहितः अस्ति। तदग्रे उच्यते यदि आत्यन्तिकत्वं नोच्यते केवलं दुःख निवृत्तिरेव मोक्षः भवतु, दुःख निवृत्तिरेव मोक्षः, तर्हि निवृत्तिर्नाम दुःखध्वंसः। यदि दुःख निवृत्ति निवृत्तिर्नाम इति ध्वंसः चेत् तर्हि दुःख निवृत्तिर्नाम दुःखध्वंसः। दुःखध्वंसस्तावत् जन्यो भवति, तर्हि तस्य उत्पत्तिः स्वयमेव सिद्ध्यति। किमर्थं तावद् साधर्म्य वैधर्म्यानां परिचयः, किमर्थं तावत् षोडश पदार्थानां तत्त्वज्ञानम्, अन्यानि अपि यानि कानि साधनानि सन्ति तेषामपि का अपेक्षा। अतः तत्र अस्मिन्नेव विचारक्रमे लिखितं तावद् आत्यन्तिक दुःख निवृत्तिः इत्यत्र यदि निवृत्तिर्नाम केवलं तावत् दुःखहानिः इत्येव उच्यते चेत् तर्हि दुःखहानिः जीवने प्रतिपदं भवति। वयं निरन्तरं जीवने दुःखहानिनिमित्तमेव प्रयत्नं कुर्मः, अस्माकं सर्वदा इच्छा इयमेव भवति यद् अस्माकं जीवने दुःखं मा भवतु। लिखितं तावत् आचार्येण बद्रीनाथ शुक्लेन शतश्लोकी ग्रन्थे सुखं मे सततं भूयात् दुःखं नैव कदाचन इति द्वे सहजे तृष्णे पुंसा सकल सम्मते समेपि प्राणिनः वाञ्छन्ति यत्तेषां जीवने कदापि दुःखं मा भवतु, सततं जीवने सुखमेव भवतु, सुखमेव भवतु, सुखमेव तावत् कल्पयन्ति। परञ्च आत्यन्तिक दुःख निवृत्ति निमित्तं यदा तावद् दुःख निवृत्ति पदार्थः यदि निवृत्तिर्नाम केवलं नाश एव, तर्हि जीवने निरन्तरं दुःखानां नाशः भवति। अद्य प्रातरेव यदि किमपि दुःखम् आसीत् तदिदानीं नष्टं, तर्हि संसारदशायामपि मोक्षस्य आपत्तिः भवेत्। एवं बहुविधा विचारः। वस्तुतः न्यायदर्शने एकविंशति दुःखध्वंसो मोक्षः इति परिकल्पितः अस्ति। एकविंशति यानि दुःखानि परिगणितानि सन्ति, षडिन्द्रिय षड्ज्ञानं षड्विषयाः सुख दुःख शरीरं चेति, एवं तावत् एकविंशति दुःखानि सन्ति, तेषां दुःखानां ध्वंसेव मोक्षः। अत्रापि महान् विचारः। कथं तावद् मनसा नित्यत्वमस्ति, सुखाद्युपलब्धि साधनम् इन्द्रियं मनः तच्च प्रत्यात्मिनी तत्त्वात् अनन्तं परमाणुरूपं किमपि परमाणुरूपम् अस्ति, यतः मनसा नित्यत्वमस्ति, नित्यत्वमस्ति यतः तथा तर्हि तस्य कथं नाशः। एवमेव श्रोतेन्द्रियस्य आकाशवत्वात् आकाशस्वरूपत्वात् तस्यापि हानिः नास्ति, कथं तावद् एकविंशति दुःखध्वंसे ध्वंसमध्ये एतयोः नाशः। तदा तत्र चर्चा कृता यद् आत्ममनसः संयोग नाशे एव तावत् मनोनाशः। एवमेव तावद् श्रोत्रेन्द्रिय विषय संयोगे एव तावत् श्रोत्रेन्द्रिय नाशः, मतलब षडिन्द्रिय नाश मध्ये एवमेव तावद् अनेके विषयाः। यथा अहं तु न्यायस्य छात्रः अस्मि इति कृत्वा निरन्तरं तु पाठयामि न विश्वविद्यालये, परञ्च यदा किञ्चित् तावत् चिन्तयामि तदा किञ्चित् आयाति बुद्धौ। परञ्च अग्रे किरणावलीकारेण किं विहितं, किरणावलीकारेण चिन्तितं यद् दुःखात्यन्तिक निवृत्तिर्मोक्षः इति यत् परिकल्पितं तत् समीचीनं नास्ति। आत्यन्तिक नाम यदि अत्यन्ताभावः तदा तत् न संगच्छते, तर्हि तदर्थं तावद् लिखितं द्वेषजनकं यद् दुःखं तस्य नाशः तु मोक्षः नास्ति, द्वेषाजनकं दुःखं तस्य नाशः एव मोक्षः। द्वेषजनकं दुःखं तु प्रतिदिनं जीवने दुःखस्य नाशः भवति, तर्हि तत् न मोक्षपदार्थः, अपि तु द्वेषाजनकं यद् दुःखं तस्य नाशः एव मोक्षः। इत्येवं रूपेण तत्र बहुधा चिन्तनं कृतमस्ति। वस्तुतः तावद्
वैशेषिकदर्शने किरणावलीकारेण तावत् विस्तरेण एते सर्वे विषयाः चिन्तिताः। वस्तुतः उदयनाचार्यस्य महद् योगदानमस्ति न्यायक्षेत्रे, विशेषतः न्यायदर्शनक्षेत्रे, न्यायवैशेषिकदर्शनक्षेत्रे। आत्मतत्त्वविवेकग्रन्थः तेन लिखितः। एवमेव तावद् किरणावली इति तु अत्यन्तं प्रतिष्ठितः ग्रन्थः अस्त्येव। तस्य न्यायकुसुमाञ्जलिः इति एकः ग्रन्थः अत्यन्तं तावत् विद्वद्भिः समादरणीयः। एकं श्लोकं तावद् उपस्थाप्य स्वकीयं वाचम् उपसंहरामि। न्याय उदयनाचार्यस्य मनः कीदृशमासीत्, तस्य चित्तं कीदृशमासीत्, सा समग्रं जीवनम् ईश्वरसिद्धौ यापितम्। ईश्वरः अस्ति एतदर्थमेव तेन सर्वं चिन्तनं कृतं। किरणावल्याः समापनावसरे यदा किरणावल्याः ग्रन्थस्य समापनं भवति तदा एकं श्लोकं स लिखति। इत्येवं श्रुतिनीति संप्लवजलैर्भूयो भूयोभिराक्षालिते येषां नास्पदमादधासि हृदये ते शैलसाराशयाः किन्तु प्रस्तुत विप्रतीप विधयो उच्चैर्भवच्चिन्तकाः काले कारुणिकत्वयैव कृपया ते तारणीयाः नराः। एवं भूताः आचार्याः अस्माकं देशे उत्पन्नाः। येषां तावत् मनसि हृदि तथा भावः आसीत् यदि अस्माकं ये विरोधिनः सन्ति तेषामपि परमं कल्याणं भवतु। न केवलम् अस्माकमेव, ये विरोधिनः सन्ति, बौद्धाः सन्ति, तावत् निरन्तरं ये ईश्वरस्य खण्डनं कुर्वन्ति तेपि अन्तिमे काले ईश्वरः यथा मां तारयिष्यति तथा एतेपि बौद्धाः अपि तारणीयाः इति एवं निवेदयति। अतः उदयनाचार्यस्य संस्कृतसाहित्ये विशेषतः न्यायदर्शनक्षेत्रे महद् योगदानमस्ति। अहं तावत् अत्यन्तं कृतज्ञोऽस्मि, अत्यन्तम् अहं प्रसीदामि। इयं या सभा अस्ति अस्यां सभायां तावत् उदयनाचार्यस्य कृतिं तावत् स्वीकृत्य महद्गभीरं तावत् विवेचनं जातम्। अत्र ये तावत् वक्तारः व्याख्यातारः आगताः तेषां कृते हार्दिकं कार्तज्ञं प्रकाशयामि। विशेषतः तावद् भारतीय दार्शनिक अनुसंधान परिषदः सचिव महोदयाः अपि ये सन्ति तान् प्रत्यपि अहं कार्तज्ञं प्रकाशयामि। एवं च अस्य विश्वविद्यालयस्य अस्य महाविद्यालयस्येपि आचार्याः छात्राः अत्र विशेषतः अनेके मम परिचिताः छात्राः विद्यन्ते मम पुरतः। सर्वेभ्यः कृते अहं कार्तज्ञम् आविष्कृत्य स्वकीयं वाचम् उपसंहरामि। धन्यवादः।